ॐ ध्रुवन्देवो बृहस्पतिः ध्रुवन्तैन्द्रशास्मिश्चरास्कन्दार्गदान् ध्रुवं सर्वदैवाविधागतिः ध्रुवस्थिष्ठा यः राष्ट्रमुदारया अभितिष्ठपृतन्यतः अजरे सन्तु शत्रवः इन्द्रैव वृत्रः तिष्ठा सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु। देवीं वाचमजनयन्त देवाः तां विश्वरूपाः पशवो वदन्ति सा नो मन्त्रे शमोर्जन्तुहाना धेनुर्वागस्मानुबुधष्टुतैतो सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु। गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां विषये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। श्रीगुरुचरणारविन्दाभ्यां नमः। ॐ अच्युताय नमः। ॐ अनन्ताय नमः। ॐ गोविन्दाय नमः। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ॐ भूः भूर्भुवस्वरो ममोपात्त समस्त दुर्दक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थं तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्यापूजां करिष्ये। आदौ विघ्नेश्वरपूजां करिष्ये। अवोपस्पृश्य ॐ गणानां त्वा गणपतिं भवामि। अस्मिन् बिम्बे महागणपतिं ध्यायामि। अस्मिन् बिम्बे महागणपतिं ध्यायामि। महागणपतिम् आवाहयामि। महागणपतये नमः। आसनार्थं रत्नसिंहासनं समर्पयामि। महागणपतये नमः। पादयोः पाद्यं समर्पयामि। महागणपतये नमः। नमः। मधुपर्गं समर्पयामि। महागणपतये नमः। शुद्धोदकस्नानं स्नानानन्तरमाचमनीयं समर्पयामि। महागणपतये नमः। दिव्यमङ्गलवस्त्रोत्तरीयं समर्पयामि। महागणपतये नमः। उपवीदाभरणार्थे पुष्पाणि समर्पयामि। महागणपतये नमः। गन्धकुङ्कुमाक्षदान् समर्पयामि। महागणपतये नमः। पुष्पमालां समर्पयामि। मङ्गलपुष्पैः सम्पूजयामि। ॐ महागणपतये महागणपतये नमः। शशाङ्गं पुङ्गुलं गोपं गन्धं मनोहरम् आग्नेय सर्वदेवानां गोपोऽयं त्रिविक्रमां। महागणपतये नमः। गन्धधूपमाघ्रापयामि। कार्यं भवति योग्यं तया ग्रहामङ्गलं देवं त्रैलोक्यनिरापहं। महागणपतये नमः। प्रत्यक्षदीपं दर्शयामि। धूपदीपानन्तरमाचमनीयं समर्पयामि। भूर्भुवस्सुवः अमृते अमृतोत्सवे अमृतेश्वरः अमृतवर्षणः अमृतं श्रावय श्रावय स्वाहा। अमृतं भवतो। महागणपतये नमः। नैवेद्यस्थाने यथाभागममृतं फलं निवेदयामि। आचमनीयं समर्पयामि। भूर्भुवस्सुवः भूगीप्रथमायुक्तं नागवल्लिदलयुधं कर्पूरजोर्युक्तं ताम्बूलं महागणपतये नमः। कर्पूरताम्बूलं समर्पयामि। समस्तोपचारान् समर्पयामि। ॐ नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते लम्बोदराय एकदन्ताय विघ्नविनाशिने शुभसुदाय श्रीवरदमूर्तये नमो नमः। महागणपतये नमः। मङ्गलमूर्तये नमः। कर्पूरनीराजनं दर्शयामि। आचमनीयं समर्पयामि। दिव्यमङ्गलरक्षां धारयामि। ॐ हरा योपां पुष्पं वेद पुष्पवान् प्रजावान् वृषमान् भवति। चन्द्रमा वापां पुष्पं पुष्पवान् प्रजावान् वृषमान् भवति। अगजानन पद्मार्गं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे। महागणपतये नमः। वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि। स्वर्णपुष्पाञ्जलिं प्रार्थना प्रदक्षिण नमस्कारान् समर्पयामि। अनया पूजयाराधित श्रीमहागणपतिः प्रीयताम्। ॐ तत्सत्। ॐ शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ॐ भूः। भूर्भुवस्सुवरं ममोपात्त समस्त दुरिदक्षयद्वारा श्री परमेश्वर प्रीत्यर्थं शुभे दिने शोभने मुहूर्ते अद्य ब्रह्मणः द्वितीयपरार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतकण्ठे मेरोः दक्षिणे पार्श्वे सहाब्दे अस्मिन् वर्तमाने व्यावहारिके प्रभवाति षष्ठिसंवत्सराणां मध्ये श्री विश्वावसुनाम संवत्सरे दक्षिणायने वर्षऋतौ सिंहमासे शुक्लपक्षे अद्य दशम्यां सुपतिथौ वासरः वासरस्तु मंगल भौमवासरयुक्तायां मूलनक्षत्रयुक्तायां शुभनक्षत्र शुभयोग शुभकरण एवं गुण विशेषेण विशिष्टायामस्यां वर्तमानायां मंगल दशम्यां शुभतिथौ श्री वैद्य परमेश्वर प्रसाद सिद्ध्यर्थं पूर्वप्रोष्ठपदा नक्षत्रे कुंभरासौ जातस्य श्रीलश्री दत्तात्रेय शिवबाबाजी नामधेयस्य अस्य यजमानस्य astrovet.com private limited इति नामाङ्कितस्य कार्यालयस्य निर्वाहस्थानां सोत्साहकानां मृत्यवर्गाणां सर्वेषां सेवकानां कार्यदर्शीनां सहकुटुम्बानां च अस्मिन् दिने श्री वैद्य परमेश्वर होमपूर्वक आश्लेषा नक्षत्रे कटकरासौ जातः सैरोसी नाम्याः श्रवणनक्षत्रे मकररासौ जातयः झोनराकिली नामधेयस्य श्रवणनक्षत्रे मकररासौ जातयः झोनाराकिली नाम्याः उत्तराभाद्रपदा नक्षत्रे मीनरासौ जातयः साहिकिली नामधेयस्य पूर्वभाद्रपदा नक्षत्रे कुम्भरासौ जातस्य सोफिया मथिलिडा किली नाम्याः धनिष्ठा नक्षत्रे कुंभरासौ जातस्य जेनिफर किली नामधेयस्य सबिषा नक्षत्रे कुंभरासौ जातस्य मोर्गन किली नामधेयस्य अश्विनी नक्षत्रे मेषरासौ जातयः पपाटिन् किली नाम्याः काश्यपगोत्रोद्भवस्य विशाखा नक्षत्रे तुलारासौ जातस्य उदयकुमार कुनपुली नाम्याः उत्तरफल्गुनी नक्षत्रे कन्यारासौ जातस्य शिवप्रसाद कुनपुली नामधेयस्य अपभरणी नक्षत्रे मेषरासौ जातस्य नागमणि कुनपुली नाम्याः मृगशिरो नक्षत्रे मिथुनरासौ जातस्य चन्द्रशेखर कुनपुली नाम्याः श्रीवत्सगोत्रोद्भवस्य अनुराधा नक्षत्रे वृश्चिकरासौ जातस्य भार्गव गुरुपाडी नामधेयस्य कौशिकगोत्रोद्भवस्य आश्लेषा नक्षत्रे कटकरासौ जातः जगदीश कमलप्रिया नग्जी नाम्याः पुष्यमी नक्षत्रे कटकरासौ जातयः महालक्ष्मी नाम्याः श्रवणनक्षत्रे मकररासौ जातयः शारदा शिवगामी नामधेयस्य उत्तराभाद्रपदा नक्षत्रे मीनरासौ जातयः चैतन्या निखिलेश्वर प्रजापति शर्मणः स्वाति नक्षत्रे तुलारासौ जातः सूर्यकुमारी द्वादशी नाम्याः मघानक्षत्रे सिंहरासौ जातयः नवदीप कौर नामधेयस्य काश्यपगोत्रोद्भवस्य पूर्वफल्गुनी नक्षत्रे सिंहरासौ जातस्य अनिल दुरेजा नाम्न्यः धनिष्ठा नक्षत्रे मकररासौ जातः गायत्री दुरेजा नाम्न्यः शिवगोत्रोद्भवस्य उत्तराषाढा नक्षत्रे मकररासौ जातस्य रेणुका साहल नामधेयस्य मूला नक्षत्रे धनुरासौ जातस्य ललना रघुबीर नामधेयस्य विशाखा नक्षत्रे तुलारासौ जातस्य नैजो रघुबीर नामधेयस्य कौशिकगोत्रोद्भवस्य पुनर्वसु नक्षत्रे कटकरासौ जातस्य मोहन गोपिकर नामधेयस्य पूर्वफल्गुनी नक्षत्रे सिंहरासौ जातस्य सुवर्ण गोपिकर नाम्न्यः आश्लेषा नक्षत्रे कटकरासौ जातस्य आदित्य गोपिकर नामधेयस्य भारद्वाजगोत्रोद्भवस्य पूर्वभाद्रपदा नक्षत्रे कुंभरासौ जातस्य मरिया एंटोनेटा मेरीना नाम्न्यः जन्मनक्षत्रोद्भवस्य जानकी साईराम नाम्न्यः जन्मनक्षत्रोद्भवस्य मरीना नाम्न्यः पुष्यमी नक्षत्रे कटकरासौ जातयः सनशैन टोरस ग्रीनवुड नामधेयस्य उत्तराभाद्रपदा नक्षत्रे मीनरासौ जातयः पुष्यमी नक्षत्रे कटकरासौ जातः सनशैन टोरस ग्रीनवुड नामधेयस्य उत्तराभाद्रपदा नक्षत्रे मीनरासौ जातयः रोबर्ट ग्रीनवुड नामधेयस्य पूर्वाषाढा नक्षत्रे धनुरासौ जातस्य ट्रिनिटी ग्रीनवुड नाम्न्याः धनिष्ठा नक्षत्रे कुंभरासौ जातस्य बॉबी ग्रीनवुड नामधेयस्य उत्तराषाढा नक्षत्रे मकररासौ जातस्य एलिजियो कैम्बल नाम्न्याः विशाखा नक्षत्रे तुलारासौ जातयः क्लैरिस पेरी लुइस नाम्न्याः। इंद्राक्षी स्तोत्र पारायण पूर्वक विशेषतः अनुराधा नक्षत्रे साईकुमार नामधेयस्य विशाखा नक्षत्रे अनिता साईकुमार नामधेयस्य हस्तनक्षत्रे शिवगोत्रोद्भवस्य हस्तनक्षत्रे अर्चना मणिनारायण नामधेयस्य आर्द्रा नक्षत्रे रियान् नामधेयस्य जन्मनक्षत्रे मणिनारायण नामधेयस्य जन्मनक्षत्रे सतन् इंडिया अक्वाटेक् नामाङ्कितस्य VM classic pets private limited इति नामाङ्कितस्य बेल् अक्वा प्रैवेट् लिमिटेड् इति नामाङ्कितस्य जूनिस् इन्स् नामाङ्कितस्य सतन् इंडिया अक्वा कल्चर् नामाङ्कितस्य स्थितमानस्य काश्यपगोत्रोद्भवस्य अनुराधा नक्षत्रे सुसन् कैर्फिल्ली बुर्के नामधेयस्य अनुराधा नक्षत्रे वलामो टोट् मोण्टेस् नामधेयस्य। अनुराधा नक्षत्रे रोहन् डेजोस् नामधेयस्य अनुराधा नक्षत्रे सञ्जीव अहुजा नामधेयस्य मूला नक्षत्रे सुरुचि अहुजा नामधेयस्य मृगशिरा नक्षत्रे सचित अहुजा नामधेयस्य हस्तनक्षत्रे अनुज अहुजा नामधेयस्य काश्यपगोत्रोद्भवस्य आश्लेषा नक्षत्रे शोभादेवी रुद्र पटीला नामधेयस्य रुद्रपटीला नामधेयस्य अश्विनी नक्षत्रे एन्गोलियो एम् नामधेयस्य चित्रा नक्षत्रे केटी ट्रिडिट् नामधेयस्य चित्रा नक्षत्रे सविता नामधेयस्य चित्रा नक्षत्रे डेनियल् टेन् नामधेयस्य आत्रेय कृष्णात्रेयगोत्रोद्भवस्य चित्रा नक्षत्रे मण्डपका वेङ्कट ज्योति जानकी नामधेयस्य अश्विनी नक्षत्रे सुरेश नामधेयस्य मण्डपका वेङ्कटज्योति जानकी सुरेश नामधेयस्य अश्विनी नक्षत्रे कृष्णवेणी मण्डपका नामधेयस्य जन्मनक्षत्रे लक्ष्मी नरसिंहशास्त्री मण्डपका नामधेयस्य उमा मण्डपका नामधेयस्य धनिष्ठान शिवगोत्रोद्भवस्य धनिष्ठा नक्षत्रे ज्ञानां बालकासी विश्वनाथन् नामधेयस्य धनिष्ठा नक्षत्रे डेनियल् हेन्निस् नामधेयस्य धनिष्ठा नक्षत्रे शिया फुल् खाट् नामधेयस्य स्तनक्षत्रे नितिन् आत्नी नामधेयस्य वातुलगोत्रोद्भवस्य सावर्णी यक्षगोत्रोद्भवस्य जन्मनक्षत्रे बालसुब्रह्मण्यं पी.एम. नामधेयस्य जन्मनक्षत्रे मेलेना पिक्के नामधेयस्य ज्येष्ठानक्षत्रे जर्मन् टोडर् नामधेयस्य ज्येष्ठानक्षत्रे फ्लोडिन् डोडर् नामधेयस्य ज्येष्ठानक्षत्रे नियोमि त्रिड्लि नामधेयस्य ज्येष्ठानक्षत्रे निलेश मैरो नामधेयस्य जन्मनक्षत्रे मंजुला मैरो नामधेयस्य उत्तरनक्षत्रे शिप्ला मैरो नामधेयस्य पूर्वाषाढानक्षत्रे भवेश बाग्वानी मैरो नामधेयस्य श्रवणनक्षत्रे जितेन्द्र मैरो नामधेयस्य जन्मनक्षत्रे अंजना शित्पुरा नामधेयस्य स्वाति नक्षत्रे राजीव मैरो नामधेयस्य ज्येष्ठा नक्षत्रे मिचेल् मोर्हिक् नामधेयस्य स्वाति नक्षत्रे शीला कैम्पियो नामधेयस्य कृत्तिका नक्षत्रे संजय नामधेयस्य महानक्षत्रे रॉबर्ट जोसेफ बर्नार्ड नामधेयस्य आश्लेष नक्षत्रे बॉबी डार्लिंग बर्नार्ड नामधेयस्य हस्तनक्षत्रे उत्तराषाढा नक्षत्रे रिक मैग्नोली नामधेयस्य हरिदगोस गोत्रोद्भवस्य मघानक्षत्रे अश्वत् कुण्टला नामधेयस्य ज्येष्ठा नक्षत्रे अनिता निष्यद्धं नामधेयस्य अश्विनी नक्षत्रे भार्गव सुशील नामधेयस्य ऋषील नामधेयस्य अपवर्ण नक्षत्रे रश्मिल कुरुण्टला नामधेयस्य काश्यपगोत्रोद्भवस्य मघानक्षत्रे मिल्डन् राजाराम स्वन्त नामधेयस्य पूर्वनक्षत्रे मुस्कन् मिलट् स्वन्त नामधेयस्य धनञ्जय गोत्रोद्भवस्य मघानक्षत्रे शिवकृष्णमराजोटिकुरी नामधेयस्य रेवती नक्षत्रे साई दुर्गा श्रीनिवासोटिकुरी नामधेयस्य साई दुर्गा श्रीनिवासराजो विठकुरी नामधेयस्य पूर्वनक्षत्रे कृष्णवर्मा विठकुरी नामधेयस्य काश्यपगोत्रोद्भवस्य मृगशिरा नक्षत्रे जोश हेण्ड्रिक्स् नामधेयस्य मृगशिरा नक्षत्रे धन्वन्त् एच् नामधेयस्य मृगशिरा नक्षत्रे आटिमस् एफि नामधेयस्य मृगशिरा नक्षत्रे काशीराम गजाभिराम नामधेयस्य पूर्वनक्षत्रे भुवनेश्वरी श्रीरामुलु नामधेयस्य विशाखा नक्षत्रे तुलसी लक्ष्मी उदयकुमार नामधेयस्य मूला नक्षत्रे उमादेवी नटेश्वरन् नामधेयस्य विष्णुगोत्रोद्भवस्य पुनर्वसु नक्षत्रे निखिल दलाल नामधेयस्य पूर्वाषाढा नक्षत्रे पीनस दलाल नामधेयस्य रोहिणी नक्षत्रे टैरी विक्रम दलाल नामधेयस्य पुनर्वसु नक्षत्रे करणपाल सिंह बामराक नामधेयस्य पूर्वबल नक्षत्रे त्रिपादे देशमुख नामधेयस्य स्वाति नक्षत्रे रामनिक कौर बाहराज नामधेयस्य पूर्वाषाढा नक्षत्रे जास्लम मद्रो नामधेयस्य मदरो नामधेयस्य आत्रेय गोत्रोद्भवस्य पूर्वाषाढा नक्षत्रे सुनीत कुलकर्णी नामधेयस्य पूर्वाषाढा नक्षत्रे लिजा लोप्स् नामधेयस्य कौशल्य गोत्रोद्भवस्य वशिष्ठ श्रीवत्स गोत्रोद्भवस्य पूर्वाषाढा नक्षत्रे निर्मल शर्मा नामधेयस्य अपवर नक्षत्रे इंद्रा शर्मा नामधेयस्य काश्यप गोत्रोद्भवस्य पूर्वभाद्रपद नक्षत्रे श्वेता समो नामधेयस्य पूर्व नक्षत्रे ग्लोस्टेन् ललट मोहना गर्नर् नामधेयस्य रेवी नक्षत्रे अमेतिष्ट मेरी गर्नर् जुल्की नामधेयस्य स्त्रा नक्षत्रे डेविड मिचेल कैस्टिन नामधेयस्य पुष्यनक्षत्रे रूबी डोण्टो नामधेयस्य पूर्वबल नक्षत्रे रोस्टन पूर्वबल नक्षत्रे लोस्टन ललट मोहना गर्नर नामधेयस्य रेवती नक्षत्रे अमेतिष्ट मेरी गर्नर सिल्की नामधेयस्य। चित्रानक्षत्रे डेविड् मिचेल् क्यास्टिन् नामधेयस्य उत्तरबलनक्षत्रे क्यार्क् डोण्टो नामधेयस्य पूर्वाबलनक्षत्रे प्रभाकरन् गोपाल् नामधेयस्य रेवतीनक्षत्रे श्रीदेवी प्रभाकरन् गोपाल् नामधेयस्य धनिष्ठानक्षत्रे सौत् प्रभा नामधेयस्य अर्धानक्षत्रे चन्द्रदास् गोपाल् नामधेयस्य सदभिषनक्षत्रे आशा नामधेयस्य काश्यपगोत्रोद्भवस्य अगस्त्यगोत्रोद्भवस्य सदभिषनक्षत्रे बर्बरा कैटिट् नामधेयस्य हस्तनक्षत्रे किल्पिल् लिण्डोन् नामधेयस्य पूर्वभाद्रपदानक्षत्रे मालेसियस् मेट्लियोस् नामधेयस्य श्रवणनक्षत्रे त्रिष् बर्णन् नामधेयस्य भारद्वाजगोत्रोद्भवस्य श्रवणनक्षत्रे आदित्या मुरलीधर् नामधेयस्य स्वातिनक्षत्रे निबेसस्पात्रे नामधेयस्य स्वातिनक्षत्रे रामकृष्ण प्रेमराजरावु नामधेयस्य रामकृष्ण प्रेमराजरावु नामधेयस्य उत्तराषाढनक्षत्रे लिण्डा डिन्नी लेवी नामधेयस्य उत्तराषाढनक्षत्रे अलेक्साण्डर् होन्गी नामधेयस्य आर्द्रनक्षत्रे क्याट्रिन् एण्ड्रियो नामधेयस्य आर्द्रनक्षत्रे इन्द्रा मेरी मियोनिक् म्याक् नामधेयस्य उत्तरा मातृगोत्रोद्भवस्य श्रवणनक्षत्रे याशिका उत्तराषाढनक्षत्रे नित्या अनन्तसुब्रह्मण्यन् नामधेयस्य पूर्वबलनक्षत्रे श्रीकान्त कृष्णन् नामधेयस्य रोहिणीनक्षत्रे अंकिता श्रीकान्त नामधेयस्य मनोजनक्षत्रे अनिता श्रीकान्त नामधेयस्य शिवगोत्रोद्भवस्य उत्तरभाद्रपदानक्षत्रे आर्या काशी विश्वनाथन् नामधेयस्य शिवगोत्रोद्भवस्य उत्तरभाद्रपदानक्षत्रे सूर्या काशी विश्वनाथन् नामधेयस्य शिवगोत्रोद्भवस्य उत्तरफलनक्षत्रे आर्यान् पिलरिक् नामधेयस्य उत्तरफलनक्षत्रे रोन्ल्याण्ड् रेडियो फ्लो नामधेयस्य उत्तरफलनक्षत्रे पूर्णिमा गोपीनाथ नामधेयस्य कौशिकगोत्रोद्भवस्य उत्तरफलनक्षत्रे मणिकण्ठन् नामधेयस्य उत्तरफलनक्षत्रे किరణ் पिण्डो नामधेयस्य आर्द्रानक्षत्रे रोडियोरोस् पिनिडो नामधेयस्य उत्तरफलनक्षत्रे किरण पेनिडो नामधेयस्य आर्द्रानक्षत्रे रोडियो रोस् पेनिडो नामधेयस्य मूलनक्षत्रे जोस् प्यार्लेस् पेनिडो नामधेयस्य जन्मनक्षत्रे रोस् डी पिनिडो नामधेयस्य रेवतीनक्षत्रे त्रिषा शौ रोसी गार्लियो त्रिषा शौ नामधेयस्य जन्मनक्षत्रे रोसियो गार्लि नामधेयस्य जन्मनक्षत्रे लीला प्यार्लियो नार्वे लिडनो नामधेयस्य विशाखानक्षत्रे हंसिका जैन् नामधेयस्य विशाखानक्षत्रे पार्के पल्के नामधेयस्य विशाखानक्षत्रे अनिल्कुमार् नामधेयस्य विशाखानक्षत्रे दिम्बिरिनान् नामधेयस्य अस्य यजमानस्य सर्वेषां महाजनानां सहकुटुम्बानां क्षेमस्थैर्य धैर्य शौर्य वीर्य विजय अभय आयुरारोग्य ऐश्वर्याणाभिवृद्ध्यर्थं धर्मार्थ काम्यमोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थम् इष्टकाम्यार्थ सिद्ध्यर्थं सत्संतान सौभाग्य समृद्ध्यर्थं समस्त दुरितोपशान्त्यर्थं श्री वैद्यपरमेश्वर अनुग्रह प्रसादेन सर्व रोग पीडा परिहार सिद्ध्यर्थं देह आरोग्य प्राप्त्यर्थं रोग दृढगात्रदा सिद्ध्यर्थं इन्द्राक्षी स्तोत्र पारायण पूर्वक वैद्य परमेश्वर अष्टक पारायण पूर्वक वैद्य परमेश्वर होम कर्म करिष्ये वैद्य परमेश्वर होम कर्म करिष्ये अपौपस्पृश्य ओम गणानां त्वा गणपतिं हवामहे कविं कवीनामुपस्रवस्तमां ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानः शृण्वन्नोदभिस्वे अस्माद्बिम्बासम्भोजितं महागणपतिं यथास्थानं प्रतिष्ठापयामि शोभनार्थे क्षेमाय पुनरागमनाय च। ओम ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विषीमदस्सुरुचो वेनावः स बुद्ध्यापमास्य विष्ठा सतस्तयो नमसतस्तविवः नागे सुपर्णमुपजत्पदन्तकं हृदा वेनन्तो अभ्यचक्षुत्वा हिरण्यपक्षं वरुणस्य दूतं यमस्य जोनोषकुटुम्भरण्यम् आप्याय समेतु ते विश्वतः सोमवृष्णियम् यो रुद्रोऽग्नव्योऽप्स्यो नमोऽस्तु इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य पागुं सुरे इन्द्रं विश्वाविवृधं समुद्रविचसंगिरः रथीतमगुं रथीनां वाजानागुं सत्पतिं पतिम् आपो वा इदगुं सर्वं विश्वाभूतान्यापः प्राणावाहापः पशवापो नमापो मृतमापः सम्राडापो विराडापः स्वराडापश्छन्दागस्यापो ज्योतिगस्यापो यजोगस्यापः सत्यमापः सर्वा देवता आपो भुवस्वरापवो अपः प्रणयति श्रद्धा वा आपः श्रद्धामेवारभ्यः प्रणीय प्रसरति अपः प्रणयति यज्ञो वा आपः यज्ञमेवारभ्यः प्रणीय प्रसरति अपः प्रणयति वज्रो वा आपः वज्रमेव भ्रातृजेभ्यः प्रहृत्य प्रणीय प्रसरति अपः प्रणयति आपो वै रक्षोऽग्निः। अपः प्रणयति आपो वै देवानाहं प्रियन्धाम देवानामेव प्रियन्धाम प्रणीय प्रचलति अपः प्रणयति आपो वै सर्वा देवताः देवता एवारभ्यः प्रणीय प्रचलति अपः प्रणयति आपो वै शान्ताः शान्ताभिरेवास्य शुचकं शमयति देवो वस्सवितोत्तुनातो अच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः सहिरत्नानि दासुषे सुवादशविदाभगः तं भागं चित्रमीमहे कूर्चाग्रे राक्षस अन्घोरान् शुन्धिकर्मविघातिनः त्वामर्पयामि कुम्भेऽस्मिन् साफल्यं गुरुकर्मणि वृक्षराजसमद्भूता शाखायाः पल्लवत्वचः युष्मान् कुम्भेष्वर्पयामि सर्वदोषापुनत्तये नारिकेलसमुद्भूतत्रिनेत्रहरसंविदा शिखया दुरितं सर्वं पापं बीजाञ्च मेनुदा तीर्था जनदाहृदाः आयान्तु देवपूजार्थं दुरिदक्षजकारकाः इमं मे वरुणश्रीहवमद्यातु मृडया त्वामवस्युराजके त्वाजामि ब्रह्मणान्तमानस्तदाशाः हस्ते यजमानो हविर्भिः हेरमानो वरुणेह बौद्धिरुषकं समानाजः प्रमोषीः भूर्भुवस्वरो अस्मिन् कुम्भे सकलतीर्थाधिपतिं श्रीवरुणं ध्यायामि श्रीवरुणम् आवाहयामि वरुणस्य इदमासनं वरुणाय नमः सकलाराधनैः सुवर्चितम् ॐ वज्रदंष्ट्रं त्रिनयनं कालकण्ठमरिन्दमं सहस्रकरमत्युग्रं वन्दे शम्भुमुमापतिं बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणम् अस्मिन् कलशे प्रतिमायां बालाम्बिका समेतं वैद्यपरमेश्वरं ध्यायामि बालाम्बिका समेतं वैद्यपरमेश्वरम् आवाहयामि आवाहित श्री बालाम्बिका समेत वैद्यपरमेश्वराय नमः। प्राणप्रतिष्ठा महामन्त्रस्य ब्रह्मविष्णुमहेश्वरा ऋषयः ऋग्यजुस्सामाथर्वाणि छन्दांसि सकलजगत्सृष्टिस्थितिसंहारकारिणी प्राणशक्तिः परा देवता आं बीजं ह्रीं शक्तिः क्रों कीलकम् आवाहित श्री बालाम्बिका समेत वैद्यपरमेश्वराणां प्राणप्रतिष्ठार्थे जपे विनियोगः। आमङ्गुष्ठाभ्यां नमः, ह्रीं तर्जनीभ्यां नमः, क्रो मध्यमाभ्यां नमः, आमनामिकाभ्यां नमः, ह्रीं कनिष्ठिकाभ्यां नमः, क्रों करतरकरपृष्ठाभ्यां नमः, आं हृदयाय नमः, ह्रीं शिरसे स्वाहा, ॐ शिखायै वषट्, आं कवचाय हं, ह्रीं नेत्रत्रयाय वोषत्, क्रोमस्त्राय फट्, भूर्भुवस्रोमच दिग्बन्धः। ध्यान रक्ताम्बोधिस्तपोदोलसुतरुणसरोजाधिरूढाकराब्जैः पाशं कोदण्डमिक्षोध्वमलिगुणमभ्यङ्कुशं मञ्जभानान् बिभ्राणासर्कपालं तृणेन रसितापीनवक्षोरुहाढ्या देवी बालार्कवर्णा भवतु सुखकरी प्राणशक्तिः पराणः। आं ह्रीं क्रों क्रों ह्रीं आं यरलवसशसों हंसः सोऽहं सोऽहं हंसः। वैद्यपरमेश्वराणां प्राणाः यः प्राणाः जीवः यस्थितः सर्वेन्द्रियाणि वाङ्मनश्चक्षुश्रोत्रजिह्वाघ्राणप्राणापानो व्यानोदानसमानाः सप्राणाः ह्यैवागत्य अस्मिन् कलशे अस्मिन् बिम्बे च सुखं चिरं तिष्ठन्तु स्वाहा। असूनीथे पुनरस्मासचक्षुः पुनः प्राणमिह नो देहि भोगं ज्योक्पश्येम सूर्यमुच्चरन्तं नोमते मृडयाः न स्वस्ति। प्राणान् प्रतिष्ठापयामि। प्राणशक्ति नमः। प्राणप्रतिष्ठापनकाले यथाभागम् अमृतं फलं निवेदयामि। आवाहितो भव, स्थापितो भव, सन्निहितो भव, सन्निरुद्धो भव, अवकुण्ठितो भव, सुप्रीतो भव, सुप्रसन्नो भव, सुमुखो भव, वरदो भव, प्रसीदत प्रसीदत स्वामिन् सर्वजगन्नाथ। यावत् होमावसानकं तावत् त्वं प्रीतिभावेन कुम्भेऽस्मिन् सन्निधिं कुरु। प्राणान् प्रतिष्ठापयामि। ॐ बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारण। वैद्यपरमेश्वराय नमः। आसनार्थं रत्नसिंहासनं समर्पयामि। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं। वैद्यपरमेश्वराय नमः। पादयोः पाद्यं समर्पयामि। भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं। वैद्यपरमेश्वराय नमः। हस्तयोः अर्घ्यं समर्पयामि। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं। वैद्यपरमेश्वराय नमः। सुखे आचमनीयं समर्पयामि। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं। वैद्यपरमेश्वराय नमः। मधुवर्गं समर्पयामि। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं। वैद्यपरमेश्वराय नमः। शुद्धोदकस्नानं स्नानानन्तरमाचमनीयं समर्पयामि। बालाम्बिकेश वैद्येश भवरोगहरेतु च जपे नामत्रयं नित्यं महारोगनिवारणं वैद्यपरमेश्वराय नमः। समर्पयामि। बालाम्बिकेश वैद्येश भवरोगहरेति च जपे नामत्रयं नित्यं महारोगनिवारणं वैद्यपरमेश्वराय नमः। उपवीताभरणार्थे पुष्पाणि समर्पयामि। बालाम्बिकेश वैद्येश भवरोगहरेति च जपे नामत्रयं नित्यं महारोगनिवारणं वैद्यपरमेश्वराय नमः। उपवीताभरणार्थे पुष्पाणि समर्पयामि। बालाम्बिकेश वैद्येश भवरोगहरेति च जपे नामत्रयं नित्यं महारोगनिवारणं वैद्यपरमेश्वराय नमः। गन्धकुङ्कुमाक्षतान् समर्पयामि। बालाम्बिकेश वैद्येश भवरोगहरेति च जपे नामत्रयं नित्यं महारोगनिवारणं वैद्यपरमेश्वराय नमः। पुष्पमालां समर्पयामि। पुष्पैः सम्पूजयामि। ॐ वरुणाय नमः। ॐ प्रचेतसे नमः। ॐ स्वरूपिणे नमः। ॐ अपाम्पतये नमः। ॐ मकरवाहनाय नमः। ॐ जलाधिपतये नमः। ॐ पाशहस्ताय नमः। ॐ तीर्थराजाय नमः। ॐ श्वेतच्छत्रधराय नमः। ॐ अनर्घमणिभूषणाय नमः। ॐ यातसाम्पतये नमः। ॐ वायुनिर्वृतिमध्यस्थाय नमः। ॐ मणिपुङ्गवाय नमः। ॐ पर्जन्यमूर्तये नमः। ॐ वरुणमूर्तये नमः। ॐ वैद्यपरमेश्वराय नमः। ॐ नमः सोमाय च नमः। ॐ रुद्राय च नमः। ॐ नमस्ताम्राय च नमः। ॐ हरुणाय च नमः। ॐ नमः शङ्गाय च नमः। ॐ पशुपतये च नमः। ॐ नमो अग्रे वधाय च नमः। ॐ भीमाय च नमः। ॐ नमो अग्रे वधाय च नमः। ॐ धूरे वधाय च नमः। ॐ नमो हन्त्रे च नमः। ॐ हनीयसे च नमः। ॐ नमो वृक्षेभ्यो नमः। ॐ हरिकेशेभ्यो नमः। ॐ नमस्ताराय नमः। ॐ नमः शम्भवे च नमः। ॐ मयोभवे च नमः। ॐ नमः शङ्कराय च नमः। ॐ मयस्कराय च नमः। ॐ नमः शिवाय च नमः। ॐ शिवतराय च नमः। ॐ नमस्तीर्थ्याय च नमः। ॐ कूल्याय च नमः। ॐ नमः पार्याय च नमः। ॐ अवार्याय च नमः। ॐ नमः प्रतरणाय च नमः। ॐ उत्तरणाय च नमः। ॐ नमः धार्याय च नमः। ॐ आलाद्याय च नमः। ॐ नमः षष्ठ्याय च नमः। फेन्याय च नमः। ॐ नमः सिगत्याय च नमः। ॐ प्रवाह्याय च नमः। ॐ नमः जिरिन्याय च नमः। ॐ प्रपथ्याय च नमः। ॐ क्षयनाय च नमः। ॐ नमः कपर्दिने च नमः। ॐ पुलस्तये च नमः। ॐ नमो गोष्ठ्याय च नमः। ॐ गृह्याय च नमः। ॐ नमस्तल्प्याय च नमः। ॐ गेह्याय च नमः। ॐ नमः काट्याय च नमः। ॐ गह्वरेष्ठाय च नमः। ॐ नमो हृदय्याय च नमः। ॐ निवेश्याय च नमः। ॐ नमः पागं सव्याय च नमः। ॐ हृदस्याय च नमः। ॐ नमः शुष्क्याय च नमः। ॐ हरित्याय च नमः। ॐ नमो लोप्याय च नमः। ॐ हुलप्याय च नमः। ॐ नमः ओर्व्याय च नमः। ॐ सौर्म्याय च नमः। ॐ नमः परन्याय च नमः। ॐ वर्णसद्याय च नमः। ॐ नमोपघरमाणाय च नमः। अभिघ्नते च नमः। ॐ नमः क्षिदते च नमः। ॐ रक्षिदते च नमः। ॐ नमो भो नमः। ॐ किरिकेभ्यो नमः। ॐ देवानागं हृदयेभ्यो नमः। ॐ नमो विक्षीणकेभ्यो नमः। ॐ नमो विचिन्वत्केभ्यो नमः। ॐ नमः निर्हते नमामि वत्केभ्यो नमः। ॐ नमः निर्हतेभ्यो नमः। ॐ नमामि वत्केभ्यो नमः। वैद्यपरमेश्वराय नमः। नानाविधपरिमलपत्रपुष्पाणि समर्पयामि। दशाङ्गं गुग्गुलो धूपं सुगन्धं सुमनोहरम् आग्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। वैद्यपरमेश्वराय नमः। सुगन्धधूपमाघ्रापयामि। साध्यं विवर्तिसंयुक्तं वह्निना योजितं मया गृहाणमङ्गलं दीपं त्रैलोक्यतिमिरापः। वैद्यपरमेश्वराय नमः। प्रत्यक्षदीपं दर्शयामि। धूपदीपानन्तरमाचमनीयं समर्पयामि। भूर्भुवस्सुवः अमृते अमृतोद्भवे अमृतेश्वर अमृतवर्षण अमृतं श्रावय श्रावय स्वाहा अमृतं भवतो वैद्यपरमेश्वराय नमः। नैवेद्यस्थाने यथाभागम् अमृतं फलं निवेदयामि। आचमनीयं समर्पयामि। पूगीफलसमायुक्तं नागवल्लिदलैर्युतं कर्पूरचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यतां वैद्यपरमेश्वराय नमः। कर्पूरताम्बूलं समर्पयामि। समस्तोपचारान् समर्पयामि। ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरा सकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठ मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। वैद्यपरमेश्वराय नमः। सर्वेषां वेदोक्तदीर्घायुष्यसिद्ध्यर्थे कर्पूरनीराजनं दर्शयामि। आचमनीयं समर्पयामि। रक्षां धारयामि। ॐ हरा योपामुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति। चन्द्रमा वापामुष्पं पुष्पवान् प्रजावान् पशुमान् भवति। वैद्यपरमेश्वराय नमः। वेदोक्तमन्त्रपुष्पाञ्जलिं स्वर्णपुष्पाञ्जलिं च समर्पयामि। अनया पूजया आराजित श्री वैद्यपरमेश्वरः प्रीयताम्। ॐ तत्सत्। ॐ। श्री वैद्यनाथाष्टकस्तोत्रपारायणम्। ॐ बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं। श्रीरामसौमित्री जटायुवेद षडाननादित्यकुजार्चिताय श्रीनीलकण्ठाय दयामयाय श्रीवैद्यनाथाय नमः शिवाय। गङ्गाप्रवाहेन्दुजटाधराय त्रिलोचनाय स्मरकालहन्त्रे समस्तदेवैरभिपूजिताय श्रीवैद्यनाथाय नमः शिवाय। भक्तप्रियाय त्रिपुरान्तकाय पिनाकिने दुष्टहराय नित्यं प्रत्यक्षलीलाय मनुष्यलोके श्रीवैद्यनाथाय नमः शिवाय। प्रभूतवातादिसमस्तरोगप्रणाशकर्त्रे मुनिवन्दिताय प्रभाकरेन्द्वग्निलो विलोचनाय श्रीवैद्यनाथाय नमः शिवाय। वाक्श्रोत्रनेत्राङ्घ्रिविहीनजन्तोः वाक्श्रोत्रनेत्राग्निसुखप्रदाय कुष्ठादिसर्वोन्नतरोगहन्त्रे श्रीवैद्यनाथाय नमः शिवाय। वेदान्तवेद्याय जगन्मयाय योगीश्वरध्येयपदाम्बुजाय त्रिमूर्तिरूपाय सहस्रनाम्ने श्रीवैद्यनाथाय नमः शिवाय। स्वतीर्थमृद्भृताभाङ्गभाजां पिशाचदुःखार्तिभयापहाय आत्मस्वरूपाय शरीरभाजां श्रीवैद्यनाथाय नमः शिवाय। श्रीनीलकण्ठाय वृषध्वजाय स्रग्गन्धभस्माद्यभिशोभिताय सुपुत्रदारादिसुभाग्यदाय श्रीवैद्यनाथाय नमः शिवाय। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणमथ श्री वैद्यनाथाष्टकस्तोत्रं सम्पूर्ण। ॐ नारद उवाच। ॐ नारदोवाच। इन्द्राक्षी स्तोत्रमाख्याहि नारायणगुणार्णवा पार्वत्यै शिवसम्प्रोक्तं परं कौतूहलं हि मे। नारायण उवाच। इन्द्राक्षी स्तोत्रमन्द्रस्य माहात्म्यं केन वोच्यते। इन्द्रेणादौ कृतं स्तोत्रं सर्वापद्विनिवारणं तदेवाहं ब्रवीम्यद्य पृच्छतस्तव नारद। अस्य श्री इन्द्राक्षी स्तोत्रमन्त्रस्य शचीपुरन्दर ऋषिः, अनुष्टुप्छन्दः, इन्द्राक्षी दुर्गा देवता, लक्ष्मीर्बीजं, भुवनेश्वरी शक्तिः, श्रीभवानीति कीलकं। सर्वेषां महाजनानाम् इन्द्राक्षी देवीनां प्रसादसिद्ध्यर्थे जपे विनियोगः। इन्द्राक्षी अङ्गुष्ठाभ्यां नमः, महालक्ष्मी तर्जनीभ्यां नमः, माहेश्वर्यै मध्यमाभ्यां नमः, अम्बुजाक्षी अनामिकाभ्यां नमः, कात्यायन्यै कनिष्ठिकाभ्यां नमः, कौमार्यै करतलकरपृष्ठाभ्यां नमः, इन्द्राक्ष्यै हृदयाय नमः, महालक्ष्म्यै शिरसे स्वाहा, माहेश्वर्यै शिखायै वषट्, अम्बुजाक्ष्यै कवचाय हुं, कात्यायन्यै नेत्रत्रयाय वौषट्, कौमार्यै अस्त्राय फट्। भूर्भुवस्वरोमिति दिग्बन्धः। ध्यानं। नेत्राणां दशभिः परिवृतामत्युग्रचर्माम्बरां हेमाभां महतीं विलम्बितशिखामामुक्तकेशान्वितां घण्टामण्डितपादपद्मयुगलां नागेन्द्रकुम्भस्थिनीम् इन्द्राक्षीं परिचिन्तयामि मनसां कल्पोक्तसिद्धिप्रदाम्। ॐ इन्द्राक्षीं द्विभुजां देवीं पीतवस्त्रद्वयान्वितां वामहस्ते वज्रधरां दक्षिणेन वरप्रदाम् इन्द्राक्षीं नौमि युवतीं नानालङ्कारभूषितां प्रसन्नवदनां भोजामप्सरो गणसेवितां द्विभुजां सौम्यवदनां पाशाङ्कुशधरां परां त्रैलोक्यमोहिनीं देवीम् इन्द्राक्षीं नामकीर्तितां पीताम्बरां वज्रधैकहस्तां नानाविधालङ्करणहं प्रसन्नां त्वामप्ससेवितपादपद्माम् इन्द्राक्षीं वन्दे शिवधर्मपत्नीम्। अथ इन्द्र उवाच। इन्द्राक्षी पूर्वतः पातु पात्वाग्नेय्यां तथेश्वरी, कौमारी दक्षिणे पातु, नैऋत्यां पातु पार्वती, वाराही पश्चिमे पातु, वायव्यां नारसिंह्यपि, उदीच्यां कालरात्री मामैशान्यां सर्वशक्तयः, भैरव्यूर्ध्वं सदा पातु पात्वधो वैष्णवी तथा। एवं दिश दिशो रक्षेत् सर्वदा भुवनेश्वरी। ॐ ह्रीं श्रीं इन्द्राक्ष्यै नमः। ॐ इन्द्राक्षी नाम सा देवी देवतैः समुदाहृता, गौरी शाकम्भरी देवी दुर्गा नाम्नीति विश्रुता, नित्यानन्दी निराहारी निष्कलायै नमोऽस्तु ते। कात्यायनी महादेवी चन्द्रघण्टा महातपाः, सावित्री सा च गायत्री ब्रह्माणी ब्रह्मवादिनी, नारायणी भद्रकाली रुद्राणी कृष्णपिङ्गला, अग्निज्वाला रौद्रमुखी कालरात्री तपस्विनी, मेघस्वना सहस्राक्षी विकटाङ्गी जटोधरी, महोदरी मुक्तकेशी घोररूपा महाबला, अजिता भद्रदानन्दा रोगहन्त्री शिवप्रिया, शिवदूती कराली च प्रत्यक्ष परमेश्वरी, इन्द्राणी इन्द्ररूपा च इन्द्रशक्तिः परायणी, सदा सम्मोहिनी देवी सुन्दरी भुवनेश्वरी, एकाक्षरी परब्राह्मी स्थूलसूक्ष्मप्रवर्धिनी, ये रक्षाकरी रक्तदन्ता रक्तमाल्याम्बरा परा, महिषासुरसंभर्त्री चामुण्डा सप्तमातृका, वाराही नारसिंही च भीमा भैरवनादिनी, श्रुतिस्मृतिर्धृतिर्मेधा विद्यालक्ष्मी सरस्वती, अनन्ता विजयापर्णा मानसोक्ता पराजिता, भवानी पार्वती दुर्गा हैमवत्यम्बिका शिवा, शिवा भवानी रुद्राणी शङ्करार्धशरीरिणी, ऐरावतगजारूढा वज्रहस्ता वरप्रदा, धूर्जटी विकटी घोरा ह्यष्टाङ्गी नरभोजिनी, भ्रामरी काञ्चि कामाक्षी क्वणन्माणिक्यनूपुरा, ह्रीङ्कारी रौद्रभेताली ह्रूङ्कार्यमृतपायिनी, त्रिपाद्भस्मत्रहरणा त्रिशिरा रक्तलोचना, नित्या सकलकल्याणी सर्वैश्वर्यप्रदायिनी, दाक्षायिनी पद्महस्ता भारती सर्वमङ्गला, कल्याणी जननी दुर्गा दुःखहन्त्री सुख कल्याणी जननी दुर्गा सर्वदुःखविनाशिनी, इन्द्राक्षी सर्वभूतेशी सर्वरूपा मनोन्मणि, महिषमस्तकनृत्यविनोदन स्फुटरणन्माणि मणिनूपुरपादुका, जनन रक्षण मोक्षविधायिनी, जयतु शुम्भनिशुम्भनिषूदिनी, शिवा च शिवरूपा च शिवशक्तिपरायिनी, मृत्युञ्जयी महामायी सर्वरोगनिवारिणी, ऐन्द्री देवी सदाकालं शान्तिमाशु करोतु मे। ईश्वरार्धाङ्गनिलया इन्द्रबिम्बा निवानना, सर्वरोगप्रशमनी सर्वमृत्युनिवारिणी, अपवर्गप्रदा रम्या आजुरारोग्यदायिनी। इन्द्रादिदेव संस्तुत्या इह मूत्रफलप्रदा इच्छाशक्तिस्वरूपा च इभ वक्त्राद्युजन्नभूः भस्मायुधाय विद्महे रक्तनेत्राय धीमहि तन्नो ज्वरहरः प्रचोदयात्। भस्मायुधाय विद्महे रक्तनेत्राय धीमहि तन्नो ज्वरहरः प्रचोदयात्। भस्मायुधाय विद्महे रक्तनेत्राय धीमहि तन्नो ज्वरहरः प्रचोदयात्। अथ ज्वरहरदेवतायै इन्द्राक्ष्यै नमः। ॐ ऐं ह्रीं श्रीं क्लीं क्लूं इन्द्राक्ष्यै नमः। ओं नमो भगवते इन्द्राक्षी सर्वजनसम्मोहिनी कालरात्रि नारसिंही सर्वशत्रुसंहारिणी अनले अभये अजिते अपराजिते महासिंहवाहिनी महिषासुरमर्दिनी हन हन मर्दय मर्दय मारय मारय शोषय शोषय दाहय दाहय महाग्रहान् संहर संहर यक्षग्रह राक्षसग्रह स्कन्दग्रह विनायकग्रह बालग्रह कुमारग्रह चोरग्रह भूतग्रह प्रेतग्रह पिशाचग्रह कूष्माण्डग्रहादीन् मर्दय मर्दय निग्रह निग्रह धूमभूतान् सन्त्रावय सन्त्रावय भूतज्वर प्रेतज्वर पिशाचज्वर उष्णज्वर पित्तज्वर वातज्वर श्लेष्मज्वर कफज्वर आलापज्वर सन्निपातज्वर माहेन्द्रज्वर कृत्रिमज्वर कृत्र्यादिज्वर एकाहिकज्वर द्व्याहिकज्वर त्रयाहिकज्वर चातुर्थिकज्वर पञ्चाहिकज्वर पक्षज्वर मासज्वर षाण्मासज्वर संवत्सरज्वर ज्वरालापज्वर सर्वज्वर सर्वाङ्गज्वरान् नाशय नाशय हर हर हन हन दह दह पच पच ताटय ताटय आकर्षय आकर्षय विद्वेषय विद्वेषय स्तंभय स्तंभय मोहय मोहय उच्चाटयोच्चाटय हुं फट् स्वाहा। ॐ ह्रीं ओं नमो भगवति त्रैलोक्यलक्ष्मी सर्वजनवशङ्करी सर्वदुष्टग्रहस्तम्भिनी कङ्काली कामरूपिणी कालरूपिणी घोररूपिणी परमन्त्र परयन्त्रप्रभेदिनी प्रतिपटविध्वंसिनी परबलदुरगविमर्दिनी शत्रुकरच्छेदिनी शत्रुमांसभक्षिणी सकलदुष्टज्वरनिवारिणी भूतप्रेतपिशाच ब्रह्मराक्षस यक्ष यमदूत शाकिनी डाकिनी कामिनी स्तंभिनी मोहिनी वशङ्करी कुक्षिरोग शिरोरोग नेत्ररोग क्षयापस्मारकुष्ठादि महारोगान् निवारिणी मम सर्वरोगं नाशय नाशय सर्वेषां महाजराणां सर्वरोगं नाशय नाशय हरां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः हुं फट् स्वाहा। ओं नमो भगवती माहेश्वरी महाचिंतामणि दुर्गे सकलसिद्धेश्वरी सकलजनमनोहारिणि कालकालरात्रि महाघोररूपे प्रतिहतविश्वरूपिणि मधुसूदिनि महाविष्णुस्वरूपिणि शिरशूल कटिशूल अंगशूल पार्श्वशूल नेत्रशूल कर्णशूल पक्षशूल पाण्डुरोग कामारादीन् संहर संहर नाशय नाशय वैष्णवी ब्रह्मास्त्रेण विष्णुचक्रेण रुद्रशूलेन यमदण्डेन वरुणपाशेन वासववज्रेण सर्वाडरीन् भञ्जय भञ्जय राजयक्ष्मक्षयरोगतापज्वरनिवारणे सर्वेषां महाजनानां सर्वज्वरं नाशय नाशय य र ल व श ष स ह सर्वग्रहान् तापय तापय संहर संहर छेदय छेदय उच्चाटयोच्चाटय ह्रां ह्रीं ह्रूं फट् स्वाहा। इन्द्राक्षी अङ्गुष्ठाभ्यां नमः, महालक्ष्मी तर्जनीभ्यां नमः, माहेश्वर्यै मध्यमाभ्यां नमः, अम्बुजाक्षी अनामिकाभ्यां नमः, कात्यायन्यै कनिष्ठिकाभ्यां नमः, कौमार्यै करतलकरपृष्ठाभ्यां नमः, इन्द्राक्षी हृदयाय नमः, महालक्ष्मी शिरसे स्वाहा, माहेश्वर्यै शिखायै वषट्, अम्बुजाक्षी कवचाय हौं, कौमार्यै कात्यायन्यै नेत्रत्रयाय वषट्, कौमार्यै अस्त्राय फटे भूर्भुवस्सुरोमिति दिग्बन्धः भूर्भुवस्सुरोमिति दिग्विमोकः गुह्यादिगुह्यगोप्त्री त्वं गृहाणस्मत्कृतं जपं सिद्धिर्भवतु मे देवी त्वत्प्रसान्मयि स्थिरान्। नारायणमुवाच एतैर्नामशतैर्दिव्यैः स्तुता शक्रेण धीमता आयुरारोग्यमैश्वर्यम् अपमृत्युभयापहं क्षयापस्मारकुष्ठादितापज्वरनिवारणं चौरव्याघ्रभयं तत्र शीतज्वरनिवारणं माहेश्वरमहामारी सर्वज्वरनिवारणं शीतपैत्तकवातादि सर्वरोगनिवारणं सन्निज्वरनिवारणं सर्वज्वरनिवारणं सर्वरोगनिवारणं सर्वमङ्गलवर्धनं शतमावर्धयेद्यस्तु मुच्यते व्याधिबन्धनात् आवर्तयन्। सहस्रास्तु लभते वाञ्छितं फलम्। एतत् स्तोत्रं महापुण्यं जपेदायुष्यवर्धनं विनाशाय च रोगाणाम् आपामृत्युहराय च द्विजैर्नित्यमिदं जप्यं भाग्यारोग्यभिवीप्सुतिभिः नाभिमात्रजले स्थित्वा सहस्रपरिसङ्ख्यया जपे स्तोत्रमिदं मन्त्रं वाचां सिद्धिर्भवेत् ततः। अनेन विधिना भक्त्या मन्त्रसिद्ध्यश्च जायते सन्तुष्टा च भवेद् देवी प्रत्यक्षा सम्प्रजायते। सायं शतं पतेन्नित्यं षाण्मासात् सिद्धिरुच्यते। चौरव्याघ्रभयस्थाने मनुसाह्यनुचिन्तयन् संवत्सरमुपाश्रित्य सर्वकामार्थसिद्धये राजां वश्यमाप्नोति षाण्मासान्नातृसंशयः। अष्टदोभिस्समायुक्ते नानायुद्धविशारदे भूतप्रेतपिशाचेभ्यो रोगारातिमुखैरपि नागेभ्यो विषयन्त्रेभ्यः आभिचारैर्महेश्वरी रक्ष मां देवी प्रत्यहं पूजिता मया। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते। वरं प्रदान्महेन्द्राय देवराज्यं च शाश्वतम्। इन्द्रस्तोत्रमिदं पुण्यं महदैश्वर्यकारणम्। इति श्री इन्द्रकृत इन्द्राक्षीस्तोत्रं सम्पूर्णं। भूर्भुवस्वरोमग्निं प्रतिष्ठाप्य अग्निमिध्वा अग्निं प्रज्वाल्य प्राक्तोऽयं निधाय परिस्तीर्य अदितेनु मन्यस्व अनुमतेनु मन्यस्व सरस्वतेनु मन्यस्व देवसवितः प्रसुवा अग्निसिद्ध्यर्थं व्याहृति होमं करिष्ये। ॐ भूर्भुवस्सुवः स्वाहा। प्रजापतये मम अस्मिन् सर्वेषां महाजनानां सहकुटुम्बानां सङ्कल्पित श्री इन्द्राक्षी स्तोत्रपारायणसहित वैद्यनाथाष्टकस्तोत्रपारायणसहित श्री वैद्यपरमेश्वरहोमकर्मणि अस्मिन् कलशे ब्रह्माणम् आवाहयामि। ब्रह्मणे नमः। सकलाराधनैः स्वर्चित। ॐ बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणम्। अस्मिन् यज्ञाग्नौ श्री वैद्यपरमेश्वरं ध्यायामि। वैद्यपरमेश्वरम् आवाहयामि। वैद्यपरमेश्वराय नमः। आसनं कल्पयामि नमः स्वाहा। वैद्यपरमेश्वराय नमः। पाद्यं कल्पयामि नमः स्वाहा। वैद्यपरमेश्वराय नमः। पाद्यं कल्पयामि नमः स्वाहा। वैद्यपरमेश्वराय नमः। आसनीयं कल्पयामि नमः स्वाहा। वैद्यपरमेश्वराय नमः। वर्गं कल्पयामि नमः स्वाहा। वैद्यपरमेश्वराय नमः। स्नानं कल्पयामि नमः स्वाहा। वैद्यपरमेश्वराय नमः। वस्त्रोत्तरीयं कल्पयामि नमः स्वाहा। वैद्यपरमेश्वराय नमः। उपवीताभरणानि कल्पयामि नमः स्वाहा। वैद्यपरमेश्वराय नमः। गन्धाक्षतां कल्पयामि नमः स्वाहा। वैद्यपरमेश्वराय नमः। पुष्पमालां कल्पयामि नमः स्वाहा। वैद्यपरमेश्वराय नमः। पुष्पैः पूजयामि वैद्यपरमेश्वराय। धूपं कल्पयामि नमः स्वाहा। वैद्यपरमेश्वराय नमः। दीपं कल्पयामि नमः स्वाहा। वैद्यपरमेश्वराय नमः। नैवेद्यस्थाने बीजापूरफलं निवेदयामि नमः स्वाहा। वैद्यपरमेश्वराय नमः। आचमनीयं कल्पयामि नमः स्वाहा। वैद्यपरमेश्वराय नमः। समस्तोपचारान् समर्पयामि। ॐ बालाम्बिकेश वैद्येश भवरोगहरेति च जपे नामत्रयं नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश वैद्येश भवरोगहरेति च जपे नामत्रयं नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश वैद्येश भवरोगहरेति च जपे नामत्रयं नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश वैद्येश भवरोगहरेति च जपे नामत्रयं नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश वैद्येश भवरोगहरेति च जपे नामत्रयं नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश वैद्येश भवरोगहरेति च जपे नामत्रयं नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश वैद्येश भवरोगहरेति च जपे नामत्रयं नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश वैद्येश भवरोगहरेति च जपे नामत्रयं नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश वैद्येश भवरोगहरेति च जपे नामत्रयं नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश वैद्येश भवरोगहरेति च निवारणं स्वाहा बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं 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 स्वाहा बालाम्बिकेश वैद्येश भवरोगहरेति च निवारणं स्वाहा बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं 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 बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा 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 भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा बालाम्बिकेश वैद्येश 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 भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश वैद्येश भवरोगहरेति च जगन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं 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 नित्यं महारोगनिवारणं। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा। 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 बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा। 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 बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा। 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 जपेन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश वैद्येश भवरोगहरेति च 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 जपेन्नामत्रयं नित्यं महारोगनिवारणं। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा। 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 बालाम्बिकेश वैद्येश भवरोगहरेत्ति च जपेन्नामत्रयं नित्यं महारोगनिवारणम्। जपेन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश वैद्येश भवरोगहरेति च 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 जपेन्नामत्रयं नित्यं महारोगनिवारणं भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश वैद्येश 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 भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा। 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 बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं जपेन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा। वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश वैद्येश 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 भवरोगहरेति च बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन् बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा। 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 बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा। बालाम्बिकेश वैद्येश भवरोगहरेति च जपेन्नामत्रयं नित्यं महारोगनिवारणं स्वाहा। सर्वत्र श्री बालाम्बिका समेत वैद्य परमेश्वराय इदं मम बालाम्बिका समेत वैद्य परमेश्वर इंद्राक्षी देवतानामनुग्रहेण ज्वारहार देवतानामनुग्रहेण च वैद्यनाथाष्टकस्तोत्रपरापारायण प्रसादेन च सर्वेषां महाजनानाम् इंद्राक्षी स्तोत्र उक्तप्रकारेण वातज्वर पित्तज्वर श्लेष्मज्वर कपज्वर कपालज्वर सन्निपातज्वर कृत्र्याहिकज्वर त्र्याहिकज्वर वातपित्तादि सकलविध ज्वर रोगाणां पादादि शिरः पर्यन्त सर्वव्याधिनिवृत्तिपूर्वक आरोग्य भाग्य वेदोक्त शतायु संपूर्णदा सिद्धिरस्तु। सर्वेषाम् अरोग दृढगात्रदा सिद्धिरस्तु। ओम अस्मिन् कर्मणि विज्ञात प्रायश्चित्त होमं करिष्ये। यज्ञस्य क्रियते मिथो अग्नेतस्य कल्पया सुगुभवेत यथा तदग् स्वाहा। पुरुषसंमितो यज्ञः यज्ञः पुरुषसंमितः अग्नेतस्य कल्पया सुखं वेद यथा तदग् स्वाहा। अग्नये कृत्वा कर्त्रा मनसा दीनदक्षाना यज्ञस्य मन्वते मर्ता सह अग्निष्टद्धोदाः कृतविद्विजा यजिष्ठो देवागमृदशो यजाति स्वाहा। भू स्वाहा अग्निदन् भुवः स्वाहा सुवः स्वाहा सूर्यायेदन् मम ॐ भूर्भुवः सुवः स्वाहा। सर्वं श्रीविष्णवे स्वाहा। नमो रुद्राय पशुपतये स्वाहा। अवपस्पृश्याथ वस्त्रादिमहापूर्णाहुतिः। ॐ युवासवासाः परिवीतागाहात् सौश्रेयाहन् भवति जायमानः सन्धीरासः कवयमुन्नयन्ति साधियो मनसा देवयन्तः साङ्गाय साधिधाय सवाहनाय सपरिवाराय सर्वालङ्कारभूषिताय वैद्यपरमेश्वराय नमः। सकञ्चुकवस्त्रं समर्पयामि नमः स्वाहा। वैद्यपरमेश्वराय नमः। पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति। साङ्गाय सायुधाय सवाहनाय सपरिवाराय सर्वालङ्कारभूषिताय श्रीवैद्यपरमेश्वराय नमः। एते गन्धपुष्पाक्षतकुङ्कुमफलताम्बूलसहितां महापूर्णाहुतिं समर्पयामि नमः स्वाहा। सप्तते अग्ने समिधः सप्त जुह्वा सप्तषे सप्तधाम प्रियाणि सप्तहोत्राः सप्तधात्वा सप्तयोनिरापणस्वाघृतेन स्वाहा। अग्नजे सप्तवतैदन्न मम देवसवितः प्रासावीः। अग्नजे नमः ब्रह्मणे नमः वरुणाय नमः सकलाराधनैः स्वर्चितम्। ॐ चित्तगुं सन्धानेन भवै यज्ञा रुद्रन्तनिम्ना पशुपतिग्स्थूलहृदये नाग्निगं हृदयेन रुद्रं लोहितेन सर्वं मतस्नाभ्यां महादेवमन्तः पार्श्वेनौशिष्टहनगं शिङ्गीनिकोश्याभ्यां श्री वैद्यपरमेश्वराय नमः। समस्त अपराधक्षमापणार्थं सन्मंगल प्राप्त्यर्थम आनंद कोलाहल कर्पूर नीराजनं दर्शयामि। आचमनीयं समर्पयामि दिव्यमङ्गलरक्षां धारयामि। ॐ हरा योपां पुष्पं वेद पुष्पवान् प्रजावाहन् पशुमान् भवति। चन्द्रमा वापां पुष्पं पुष्पवान् प्रजावाहन् पशुमान् भवति। यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः। श्री वैद्यपरमेश्वराय नमः। समस्तोपचारान् समर्पयामि। यथास्थानं प्रतिष्ठापयामि। शोभनार्थे क्षेमाय पुनरागमनाय च। ॐ देवस्य त्वा सवितुः प्रसवे अश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम् इन्द्रस्येन्द्रियेण शीयसते बलायाभिषिञ्चामि। भूर्भुवस्सु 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 वः। शताय स्वाहेत्याह शतायुर्वै पुरुषः शतवीर्यः आयुरेव वीर्यमवरुन्धे। सहस्राय स्वाहेत्याह आयुर्वै सहस्रम् आयुरेवावरुन्धे। सर्वस्मै स्वाहेत्याह अपरिमितमेवावरुन्धे। आराधित वैद्यपरमेश्वरप्रसादेन इन्द्राक्षीदेवतानां ज्वरहरदेवतानां प्रतिपरिपूर्णप्रसादेन च वैद्यनाथाष्टकस्तोत्रपारायण उक्तप्रकारेण धान्यं धनं पशुं बहुपुत्रलाभं शतशं वत्सरं दीर्घमायुः। हर हर नमः पार्वतीपतये हर हर महादेवा।